शान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु स्वस्ति वाचनम् અહીંયા આપણે રામ પરિવાર સાથે સાથે ગણપતિજીનું પણ આપણે પૂજન કરીશું ચાંદા વર્ષે मनसिदायतां स्वस्ति स्वस्ति वचसि कर्मणि भूया स्वस्ति मयं सर्वम् अक्षरपुरुषोत्तम हरि ओम स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदाः ત્યારબાદ નાણાચીને આપણે ભાવીશું કંકણવંદનમ दुःखबन्धमपाकर्तुं सुखबन्धाप्ताय पुनः धर्मबन्धमयं सूत्रं मणिबन्धे सुबध्यते आज्ञाबध्यसे नूनं निष्ठया बध्यसे तथा भक्त्यानं बध्यसे नित्यमक्षरपुरुषोत्तमे હવે આપણે સ્તુતિ કરીશું मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोद्धमुख्यं श्रीरामदूतं शरणं प्रपद्ये संकल्पः